भुष्यते यस्य नगरे रङ्गयात्रादिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम्। श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्द। श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्द। जयतु जयतु देवो देवकी नन्दनोऽयं जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः जयतु जयतु मेघश्यामलकोमलाङ्गो जयतु जयतु पृथ्वी भारनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात्। नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुं रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुं भावे भावे हृदय भवने भावयेयं भवन्तम्। नास्थाधर्मेण वसुनिचयेनैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम् एतत्प्रार्थ्यं मम बहुमतं जन्मजन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु। दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम् अवधीरितशारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि। कृष्णत्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते। चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजम् नन्दगोपतनयं परात्परं नारदादिमुनिबृन्दवन्दितम्। करचरणसरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजवीचि व्याकुले गाधमार्गे हरिसरसि विगाह्यापीयते जोजलौघम् भवमरुपरिखिन्नः खेदमद्य त्यजामि। सरसि जनयने शशङ्खचक्रे मुरभिदिमा विरमस्व चित्तरन्तुं सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम्।
माभिर्मन्दमनोविचिन्त्य बहुधा यामीश्चिरं यातनाः नामीनः प्रभवन्ति पापरिपवस्वामीननु श्रीधरः आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम् लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकळत्रत्राणभारार्दितानां विषमविषयतो ये मज्जतामप्लवानाम् भवतु शरणमेको विष्णुपोतो नराणाम् भवजलधिमगाधं दुस्तरं निस्तरेयं कथमहमिति चेतो मास्मगाः कातरत्वं सरसिजदृशिदेवे तावकी भक्तिरेका नरकभिदिनिषण्णा तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनोद्भूतमोहोर्मिमाले धारावर्ते तनयसहजग्राहसङ्घाकुले च संसाराख्ये महति जलधौ मज्जतां न स्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यानजातम् मा स्मार्षं माधव त्वामपि भुवनपते चेतसापन्भुवानान् मा भुवं त्वत्सपर्याव्यतिकररहितो जन्मजन्मान्तरेऽपि जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरं पाणिद्वन्द्वसमर्चयाच्युतकथा श्रोत्रद्वयत्वं शृणु कृष्णं लोकयलोचनद्वयहरिर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमाधोक्षजम् हे लोकाशृणुत प्रसूतिमरणव्याधेश्चिकित्सामिमां योगज्ञाः समुदाहरन्ति मुनयो यां याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयतां तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मिबहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुं मन्त्रं सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरणुः पयांसि कणिकाः फल्गुस्फुलिङ्गो नलः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रारुद्रपितामहप्रभृतयः कीटाः समस्ताः सुराः
दृष्टे यत्र सतावको विजयते भूमावधूतावधिः। बद्धेनाञ्जलिना न तेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गतेन नयनेनोद्गीर्णबाष्पाम्बुनाम् नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्षसततं सम्पद्यतां जीवितम्। हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्रकरुणापारीण हे माधवाम् हे रामानुज हे जगत्त्रय गुरो हे पुण्डरीकाक्षमाम् हे गोपीजननाथ पालय परं जानामि न त्वां विना। भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्यरक्षामणिः गोपीलोचनजातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः। शत्रुच्छेदैकमन्त्रं सकलमुपनिषद्वाक्यसम्पूज्य मन्त्रम् संसारोत्तारमन्त्रं समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रं व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रं जप जप सततं जन्मसाफल्यमन्त्रम्। व्यामोहप्रशमौषधं मुनिमनोवृत्तिप्रवृत्त्यौषधं दैत्येन्द्रार्तिकरौषधं त्रिजगतां सञ्जीवनैकौषधम् भक्तात्यन्तहितौषधं भवभयप्रध्वंसनैकौषधं श्रेयःप्राप्तिकरौषधं पिब मनः श्रीकृष्णदिव्यौषधम्। आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधयः सर्वे हुतं भस्मनि तीर्थानामवगाहनानि च गजस्नानं विना यत्पदद्वन्द्वाम्भोरुहसंस्मृतिर्विजयते देवः स नारायणः। श्रीमन्नाम प्रोच्य नारायणाख्यं केन प्राप्तुर्वाञ्छितं पापिनोऽपि हानः पूर्वं वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तुं गर्भवासादिदुःखम्। मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीयमदनुग्रह एष एव त्वद्भृत्यभृत्यपरिचारकभृत्यभृत्यभृत्यस्य भृत्य इति मां स्मरलोकनाथ। नाथेनः पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसाम् सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति। यं कञ्चित् पुरुषाधमं कतिपयग्रामेशमल्पार्थदं
सेवायै मृगयामहे नरमहो मूकावराकावयम्। मदनपरिहरस्थितिं मदीये मनसि मुकुन्दपदारविन्दधाम्नीं हरनयनकृशानुनाकृशोऽसीं स्मरसि न चक्रपराक्रमं मुरारेः। तत्त्वं ब्रुवाणानि परं परस्मात् मधुक्षरन्तीव सतां फलानि प्रावर्तय प्राञ्जलिरस्निजिह्वे नामानि नारायणगोचराणि। इदं शरीरं परिणामपेशलं पतत्यवश्यं श्लथसन्धिजर्जरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब। धारावाराकरवरसुताते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः। मुक्तिर्माया जगदविकलं तावकी देवकी ते माता मित्रं बलरिपुसुतस्त्वय्यतोऽन्यन्न जाने। कृष्णो रक्षतु नो जगत्त्रय गुरुः कृष्णं नमस्याम्यहम्। कृष्णे नामरशत्रवो विनिहिता कृष्णाय तुभ्यं नमः। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णे तिष्ठति सर्वमेतदखिलं हे कृष्ण रक्षस्व माम्। तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वं संसारसागरनिमग्नमनन्तदीनम् उद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि। नामानि नारायणपादपङ्कजं करोमि नारायणपूजनं सदा वदामि नारायणनामनिर्मलं स्मरामि नारायणतत्त्वमव्ययम्। श्रीनाथनारायणवासुदेवा श्रीकृष्णभक्तप्रियचक्रपाणे श्रीपद्मनाभाच्युतकैटभारे श्रीरामपद्माक्षहरे मुरारे। अनन्तवैकुण्ठमुकुन्दकृष्णा गोविन्ददामोदरमाधवेति वक्तुं समर्थोऽपि न वक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम्। ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमाञ्च वैष्णवीम्। क्षीरसागरतरङ्गशीकरासारतारकितचारुमूर्तये भोगि भोगशयनीयशायिने माधवाय मधुविद्विषे नमः। यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मशरावभूतां
ुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रे द्विजन्मवरपद्मशरावभूताम् तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण आळ्वारेम्पेरुमानार् जीयर् तिरुवडिगळे शरणम्।